ताम्बरान्विततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यान्धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम्। वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम्। आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम्। सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डल। राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते। कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधिसञ्जातकलानाथ कृपां कुरु। क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदर। श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः। इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्याविचारणा। इति श्री चन्द्रस्तोत्रम् सम्पूर्णम्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्।
प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। तनु वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम्। वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम्। आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम्। सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डला। राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते। कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु। क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदरा।
सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ताम्बरान्विततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम्। वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम्। आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम्। वरदं
ते कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पत्रुमसहोदरा श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रसुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं
सूत्रधरं प्रणमामि नित्यम् वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम् आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम् सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डला राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदरा श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि
प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात्। तनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम्। श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम्। आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च मुखस्थश्चतुरश्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम्। चरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम्। सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डल। राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते। कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु। क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पत्रुमसहोदर। श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधर श्वेतरुचिर्द्विबाहुः चन्द्रसुधात्मा वरदश् किरीटी श्रेयांसि मह्यम्
स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रम् यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम्। ताम्बरान्विततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम्। वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम्। आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम्। सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डला। राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते। कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु। क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदरा। श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री
चन्द्रस्तोत्रम् सम्पूर्णम् ताम्बरान्विततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम् वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम् आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम् सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डला राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पतरुमसहोदरा श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रसुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम्
शङ्करं प्रणमामि नित्यम् वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम् आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम् सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डल राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदर श्वेताम्बरः श्वेतविभूषणार्प्यः गदाधरः श्वेतरुचिर्द्विबाहुः चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपद्रवात् समुच्येतनात्र कार्या विचारणा इति श्री चन्द्रस्तोत्रम् सम्पूर्णम् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि
चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय
प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्वाय धीमहि तन्नो चन्द्रः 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 प्रचोदयात् ताम्बरान्विततनुं वरसुप्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयवरं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यम् वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं वन्दे सर्वाभरणभूषितम् आग्नेयभागे सरधो दशाश्वश्चात्रेयजो यामुनदेशगश्च प्रत्यमुखस्थश्चतुरस्रपीठे गदाधरो नो वतुरोहिणी सह चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरमकुटोज्ज्वलम् वरदं
वासुदेवस्य लोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम् सर्वं जगज्जीवयति सुधारसमयैः करैः सोमदेहि ममारोग्यं सुधापूरितमण्डला राजा त्वं ब्राह्मणानां चरमायापि सोदरः ओषधीनां चाधिपतिः रक्ष मां रजनीपते कल्याणमूर्ते वरदा करुणारसवारिधे कलशोदधि सञ्जातकलानाथ कृपां कुरु क्षीरार्णवसमुद्भूतचिन्तामणिसहोद्भव कामितार्थान् प्रदेहि त्वं कल्पतरुमसहोदरा श्वेताम्बरः श्वेतविभूषणार्प्यः गदा